नारायणीयं दशकं 41। देवी त्वदवास्यमिदं न किञ्चिद् वस्तु त्वदन्यद् बहुदेव भासि। देवासुरासृक्पनराधिरूप विश्वात्मिके ते सततं नमोऽस्तु। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। न जन्मते कर्म च देवि लोकक्षेमाय जन्मानि ददासि मातः। करोषि कर्माणि च निःस्पृहा त्वं जगद्विधात्रे सततं नमस्ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। तत्त्वत्पदं यद्ध्रुवमारुरुक्षुः पुमान्ध्रते निश्चलदेहचित्तः। करोति तीव्राणि तपांसि योगी तस्यै नमस्ते जगदम्बिकायै। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। त्वदाज्ञया वात्यनिलो नलश्च ज्वलत्युदेति द्रुमणि शची च। निजैर्निजै कर्मभिरेव सर्वे त्वां पूजयन्ते वरदे नमस्ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। भक्तिर्नवल्या यत एव देवी रागाधिरोगाभिभवादिमुक्ताः। मर्त्यादयस्त्वत्पदमाप्नुवन्ति तस्यै नमस्ते भुवनेशि मातः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। सर्वात्मना यो भजते त्वदङ्घ्रिं माया तवामुष्य सुखं ददाति। दुःखं च सा त्वद्विमुखस्य देवी मायाधिनादे सततं नमस्ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। दुःखं न सुखं सुखं च त्वद्विस्मृतिर्दुःखमसह्यभारं। सुखं सदा त्वत्स्मरणं महेशि लोकायशं देहि नमो नमस्ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। पतन्तु ते देवि कृपाकटाक्षाः सर्वत्र भद्राणि भवन्तु नित्यं। सर्वोऽपि मृत्योऽमृतत्वमेतु नश्यन्तु अभद्राणि शिवे नमस्ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। नमो नमस्ते अखिलशक्तियुक्ते नमो नमस्ते जगतां विधात्रे। नमो नमस्ते करुणार्द्रचित्ते नमो नमस्ते सकलार्तिहन्त्रे। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। दुर्गे महालक्ष्मी नमो नमस्ते। भद्रे मघावाणी नमो नमस्ते। कल्याणी मातङ्गी रमे भवानी सर्वस्वरूपे सततं नमस्ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। यत्किञ्चिदज्ञातवदेह देवी नारायणीयं रचितं मयेदम्। अभद्रनाशाय सतामिताय तव प्रसादाय च नित्यमस्तु। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। सच्चिदानन्दरूपान्ता गायत्री प्रतिपादिता नमामि ह्रीमहीं देवीं धियो यो न प्रचोदयात्। जय आदिपराशक्ति की जय।